अथ अष्टनवतितमः सर्गः रसातलम् प्रविष्टायाम् वैदेह्याम् सर्ववानराः चुक्रुशुः साधु साध्वीति मुनयो रामसन्निधौ दण्डकाष्ठमवष्टभ्य बाष्पभ्याकुलिते क्षणः अवाक्षिरादीनमना रामो यासीत् सुदुःखितः स रुदित्वा चिरम् कालम् बहुशो बाष्पमुत्सृजन् क्रोधशोकसमाविष्टो रामो वचनमब्रवीत् अभूतपूर्वम् शोकम् मे मनः स्प्रष्टुमिवेच्छति पश्यतो मे यथा नष्टा सीता श्रीरिवरूपिणी सा दर्शनम् पुरा सीता लङ्काम् पारे महोदधे दधेः ततश्चापि मया नीता किम् पुनर्वसुधातलात् वसुधे देवि भवति सीता निर्यात्यताम् मम दर्शयिष्यामि वा रोषम् यथा मामवगच्छसि कामम् श्वश्रूर्ममैव त्वम् त्वत्सकाशात् मैथिली कर्षता फालहस्तेन जनकेनोद्धृता पुरा तस्मान्निर्यात्यताम् सीताम् विवरम् वा प्रयच्छ मे पातालेनाकपृष्ठे वा बसेयं सहितस्तया आनयत्वं हितां सीतां सीताम् मत्तोऽहम् मैथिलीकृते न मे दास्यसि चेत्सीताम् यथारूपाम् महीतले सपर्वतवनाम् कृष्णाम् विधमिष्यामि ते स्थितिं नाशयिष्याम्यहम् भूमिम् सर्वमापो भवन्त्विह एवम्ब्रुवाणे काकुत्स्थे क्रोधशोकसमन्विते का ब्रह्मासुरगणैः मुवाच रघुनन्दनम् राम रामन सन्तापम् कर्तुमर्हसि सुव्रत स्मरत्वम् पूर्वकम् भावम् मन्त्रम् चामित्रकर्शन न खलु त्वाम् महाबाहो स्मारयेयमनुत्तमम् इमम् मुहूर्तम् दुर्धर्ष स्मरत्वं जन्म वैष्णवम् सीता हि विमला साध्वी तव पूर्वपरायण नागलोकम् सुखम् प्रायात् त्वदाश्रयतपोबलात् स्वर्गे ते सङ्गमो भूयो भविष्यति न संशयः अस्यास्तु परिषन्मध्ये यद्ब्रवीमि निबोध तत् एतदेव हि काव्यम् ते काव्यानामुत्तमम् श्रुतम् सर्वम् विस्तरतो रामा व्याख्या जन्म प्रभृति वीरा सुखदुखोपेवनम भविष्युत चेह सर्वीकिना आदिव्यदं राय सर्व प्रतिष्ठित नई हन्योहति का यशोभागराघवाद्रिते श्रुतं ते पूर्वमेतद्धि मया सर्वं सुरैः सह दिव्यमद्भुतरूपं च सत्यवाक्यमनावृतं सत्वं पुरुषशार्दूल धर्मेण सुसमाहितः शेषं भविष्यं काकुत्स्थः काव्यम् रामायणम् शृणु उत्तरम् नाम काव्यस्य शेषमत्र महायशः तच्छृणुस्व महातेज ऋषिभिः सार्धमुत्तमम् न खल्वन्येन काकुत्स्थ श्रोतव्यमिदमुत्तमम् परमो ऋषिणा वीर यैव रघुनन्दना एतावदुक्त्वा वचनम् ब्रह्मा त्रिभुवनेश्वरः जगामत्रिदिवम् देवो देवैः सह बान्धवैः ये च तत्र महात्माना ऋषयो ब्राह्मलौकिकाः ब्रह्मणा समनुज्ञाता न्यवर्तन्त महौजसः उत्तरम् श्रोतु मनसो भविष्यम् यच्च राघवे ततो रामः शुभाम् वाणीम् देवदेवस्य भाषिताम् श्रुत्वा परमतेजस्वी वाल्मीकिमिदमब्रवीत् भगवन् श्रोतु मनसा ऋषयो ब्राह्मलौकिकाः भविष्यदुत्तरं यन्मे श्वो भूते सम्प्रवर्तताम् एवम् विनिश्चयम् कृत्वा सम्प्रगृह्य कुशीलभौ तम् जनौघम् विसृज्याथ पर्णशालामुपागमत् तामेव शोचतः सीता सा व्यतीता च शर्वरी इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे अष्टनवतितमः सर्गः